यारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणैखुधिमते तस्कराणां पतये नमो नमः श्रेकायभ्यो जिघागुंसद्भ्यो मुसुनतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विक्रन्तानां पतये नमः नमौष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नमैखुमद्भ्यो धन्वाभ्य च वो नमो नमो आतन्वानेभ्यः प्रतिदधानेभ्य च वो नमो नमो आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यो आसीनेभ्यश्च वो नमो नमो तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नमः आव्याधिनिभ्यो विविधयन्तीभ्यश्च वो नमो नमो गणाभिस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो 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 नमः स्वनिभ्यो मृगैभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च पुलस्त कपर्दिने च विप्तकेशाय च नमः सहस्राख्याय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीढुष्टमाय च कुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बरेखीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नमो आसवे चाजिराय च नमः शीघ्र्याय च शिभ्याय च नमौर्म्याय च वस्वन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च खेम्याय च नमः श्लोक्याय च वस्वन्याय च नमो उर्वर्जाय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नम आसुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च खुदिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः कूप्याय च वट्याय च नमो विघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमः वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च।